श्री गणेश मानस पूजा स्तोत्र वात्सल्य भाजन मगाधिप कन्यकाया मात्सर्य शून्य हृदयैर्भुवि भावनीय प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीत दुरन्तराय योगीन्द्रमानस सरोरुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचि मनोज्ञ पार्श्व सान्द्री भवनमरकतावलिमे चकाभ मुक्तामणि प्रकरमे दुरिरान्तराल रतनासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घ्यगुणाभिराम प्रत्योहवार्ण सुवार्ण वक्त्रतुभ्य प्रत्याहृतैरखिल पुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्र आचूडमाचरणमप्यविसिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमचाश्चुलुकीकृताश्चः किं वा भवामि सफलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिषु चम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरतिरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्यभाव स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्ध्यभरितान् सुवनुसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्त पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सरमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्यकलयेन च भोग्यजाता भाग्यं न वा विषयलं पटता निदान वैराग्यमेव सुतरामुपलम्बयन मां स्वामिन समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानस पूजनं यः कैवल्यदं सुललितं पठति भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्यसौदमचिरादनुवीक्ष्यते सः श्रीगणेशकवच ध्यायेत् सिंहगतं विनायकममो दिग्बाहुमाद्ययुगे प्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदा द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभो तुर्ये तो द्विभुजं सितांगरुचिरं
सर्वार्थदं सर्वदा विनायकः शिखां पातो परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातो भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठ पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पादो प्रमोदः पृष्ठतो वतु प्राच्यां रक्षतु बुद्धीश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया देशान्यामेष नन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत्तत् फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय
प्रत्योहजात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीत दुरन्तराय योगीन्द्रमानस सरोरुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचि मनोज्ञ पार्श्व सान्द्री भवनमरकतावलिमे चकाभ मुक्तामणिप्रकरमे दुरिरान्तराल रतनासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घ्यगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम् आचूडमाचरणमप्यविसिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमचाश्चुलुकीकृताश्चः किं वा भवामि सफलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरतिरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्यभाव स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्ध्यभरितान् सुवनुसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपम् चोस्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्त पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सरमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्यकलयेन च भोग्यजातम् भाग्यम नवा विषयलं पटता निदान वैराग्यमेव सुतरामुपलम्बयनमा स्वामिन समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थम गणाधिपतिमानस पूजनम यः कैवल्यदम सुललितं पठति भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्य सौदमचिरादनुवीक्षते सह श्री गणेश कवच ध्यायेत् सिंहगतं विनायकममो दिग्बाहुमाद्ययुगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदा द्वापारे तु गजाननं युगभुजं रक्तांगरागम विभो तुर्ये तो द्विभुजं सितांगरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातो परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः
ललाटं काश्यपः पातो भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्त्वमुखं कण्ठ पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पादो प्रमोदः पृष्ठतो वतु प्राच्यां रक्षतु बुद्धीश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया देशान्यामेष नन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद् यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत्तत् फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीत दुरन्तराय
योगीन्द्रमानस सरोरुहंस विकास लीला विशेष चतुरम निगमांतनिष्ठ माणिक्यमंजुल मरीचि मनोज्ञ पार्श्व सांद्री भवन मरकतावली में चकाभ मुक्तामणि प्रकरमे दुरिनांतराल रतनासनं तव हृदा परिकल्पयामि गंगादि पुण्य सरितां परिपूत तीर्थे पाद्यं तवाद्यधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घ्य गुणाभिराम प्रत्योहवारण सुवारण वक्त्र तुभ्यं प्रत्याहृतैरखिल पुण्य सरिद्वराभ्य तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम् आचूडमाचरणमप्यविसिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमचाश्चुलुकीकृताश्चः किं वा भवामि सफलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिषु चम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरतिरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्यभाव स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्ध्यभरितान् सुवनुसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरणद्वय विघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्त पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सरमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्यकलयेन च भोग्यजाता भाग्यं न वा विषयलं पटता निदान वैराग्यमेव सुतरामुपलम्बयन मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानस पूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्य सौदमचिरादनुवीक्ष्यते सः श्रीगणेश कवच ध्यायेत् सिंहगतं विनायकममो दिग्बाहुमाद्ययुगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभो तुर्ये तो द्विभुजं सितांगरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातो परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातो भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः
वाचं विनायकः पातो दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठ पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पादो प्रमोदः पृष्ठतो वतु प्राच्यां रक्षतु बुद्धीश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया देशान्यामेष नन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत्तत् फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीय प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तराय योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठ माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवनमरकतावलिमे चकाभ
मुक्तामणिप्रकरमे दुरिरान्तराल रतनासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घ्यगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यः तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्त्रम् आचूडमाचरणमप्यविसिच्य तीर्थे आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमचाश्चुलुकीकृताश्चः किं वा भवामि सफलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकोलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरतिरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमान आराध भजामि तु कदा कृतकृत्यभाव स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्ध्यभरितान् सुवनुसूनवेति आज्जल्पुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपम् चोस्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्त पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सरमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिनगणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्यकलयेन च भोग्यजाता भाग्यं न वा विषयलं पटता निदान वैराग्यमेव सुतरामुपलम्बयन मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानस पूजनं यः कैवल्यदं सुललितं पठति भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्य सौदमचिरादनुवीक्षते सः श्रीगणेश कवच ध्यायेत् सिंहगतं विनायकममो दिग्बाहुमाद्ययुगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदा द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभो तुर्ये तो द्विभुजं सितांगरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातो परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातो भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठ पातु देवो गणञ्जयः
स्कंधौ पातु गजस्कंधः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिंगं गुह्यं सदा पातु वक्रतुंडो महाबलः गणक्रीडो जानुजंघे ऊरु मंगलमूर्तिमान् एकदंतो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अंगुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वांगानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पादो प्रमोदः पृष्ठतो वतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया देशान्यामेष नन्दनः दिव्या व्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोऽवतु ऊर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद् यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत्तत् फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्ध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानव संभवा।